ओम श्री गणेशाय नमः। अथ श्री पंचमुखी हनुमत कवचम विनियोगः। ओम अस्य श्री पंचमुखी हनुमत कवच स्तोत्रस्य श्रीरामचंद्र ऋषिः अनुष्टुप् छन्दः। श्रीरामचंद्रो देवता, सीता इति बीजं, हनुमानिति शक्तिः। हनुमत प्रीत्यर्थे जपे विनियोगः। अथ ध्यानम्। वन्दे वानर नारसिंह खगराट् क्रोडाश्ववक्त्रान्वितं दिव्यालङ्करणं त्रिपञ्चनयनं देदीप्यमानं रुचा। हस्ताब्जैरसिखेटपुस्तकसुधा कुम्भाङ्कुशाद्रिमहलं खट्वाङ्गं फणिभूरुहं दशभुजं सर्वारिवीरापहं। श्रीरामदूताय आञ्जनेयाय वायुपुत्राय महाबलाय सीताशोकनिवारणाय महाबलप्रचण्डाय लङ्कापुरी दहनाय फाल्गुनसखाय कोलाहल सकल ब्रह्मांड विश्वरूपाय सप्तसमुद्रान्तराललङ्घिताय पिङ्गलनयनायामित विक्रमाय सूर्यबिम्बफलसेवाधिष्ठित पराक्रमाय सञ्जीवन्या अंगदलक्ष्मण महाकपिसैन्यप्राणदात्रे दशग्रीव विद्वंसनाय रामेष्टाय सीतासहित रामचन्द्रवरप्रसादाय षट्प्रयोगागम पंचमुखी हनुमन मंत्र जपे विनियोगः। ओम हरिमर्कटमर्कटाय स्वाहा। ओम हरिमर्कटमर्कटाय वं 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 वषट् स्वाहा। ओम हरिमर्कटमर्कटाय फं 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 फट् स्वाहा। ओम हरिमर्कटमर्कटाय खं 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 मारणाय स्वाहा। ओम हरिमर्कटमर्कटाय ठं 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 स्तंभराय स्वाहा। ओम हरिमर्कटमर्कटाय डं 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 आकर्षणाय सकल संपत्कराय पंचमुखी वीर हनुमते स्वाहा। ओम ढं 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 कूर्ममूर्तये पंचमुखी हनुमते पारयंत्र तंत्रोच्चाटनाय स्वाहा। कं खं गं घं ङं चं छं जं झं यं टं ठं डं ढं णं तं थं दं धं नं पं फं बं भं मं यं रं लं वं शं सं शं हं शं स्वाहा इति दिग्बन्धः। ओम पूर्वकपिमुखाय पंचमुखी हनुमते ठं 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 सकल शत्रु संहरणाय स्वाहा। ओम दक्षिणमुखाय पंचमुखी हनुमते करालवदनाय नरसिंहाय ह्रां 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 सकल भूत प्रेत दमनाय स्वाहा। ओम पश्चिम मुखाय गरुडासनाय पंचमुखी वीर हनुमते मम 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 सकल विषहराय स्वाहा। ओम उत्तर मुखे आदिवराहाय लं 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 नरसिंहाय नीलकंठाय पंचमुखी हनुमते स्वाहा। ओम अंजनासुताय वायुपुत्राय महाबलाय रामेष्टफाल्गुनसखाय सीताशोकनिवारणाय लक्ष्मणप्राणरक्षकाय कपिसैन्यप्रकाशाय दशग्रीवाभिमानदहनाय श्रीरामचन्द्रवरप्रसादकाय महावीर्याय प्रथम ब्रह्मांडनायकाय पंचमुखी हनुमते भूत प्रेत पिशाच ब्रह्म राक्षस शाकिनी डाकिनी अंतरिक्ष गृह परयंत्र परतंत्र सर्वग्रहोच्चाटनाय सकल शत्रु संहरणाय पंचमुखी हनुमद्वर प्रसादाय सर्वरक्षकाय जम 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 स्वाहा। पठित्वेदं तु कवचं महान्तं कवचं पठेत् एकवारं पठे नित्यं सर्वशत्रुनिवारणं द्विवारं तो पठे नित्यं पुत्रपौत्र प्रवर्धनं त्रिवारं पठते नित्यं सर्वसंपत्करं परं चतुर्वारं पठे नित्यं सर्वमर्त्यवशंकरं पंचवारं पठे नित्यं सर्वरोगनिवारणं षड्वारं तो पठे नित्यं सर्वदेववशीकरं सप्तवारं पठे नित्यं सर्वकामार्थसिद्धिदम् अष्टवारं पठे नित्यं सर्वसौभाग्यदायकं नववारं पठे नित्यं सर्वैश्वर्यप्रदायकं
दशवारं पठेन्नित्यं त्रैलोक्यज्ञानदर्शनम् एकादशं पठेन्नित्यं सर्वसिद्धिं लभेन्नरः कवचं स्मृतिमात्रेण महालक्ष्मीफलप्रदम् तस्माच्च प्रयता भाव्यं कार्यं हनुमतः प्रियम् श्रीलाङ्गूलास्त्रशत्रुञ्जय हनुमतस्तोत्रम् अथ ध्यानम् श्रीमन्तं हनुमन्तमातररिपो भेदभोभृत्तटभ्राजितं चाल्पद्वालधिबन्धवैर्निचयं चामीकराद्रिप्रभम् अष्टौ रक्तपिशङ्गनेत्रनलिनं भ्रूभङ्गभङ्गस्फुरत् प्रोद्यच्चण्डमयूखमण्डलमुखं दुःखापहं दुःखिनां कौपीनं कटिसूत्रमोञ्जजिनयुग देहं विदेहात्मजा प्राणाधीशपदारविन्दनिरतं स्वान्तः कृतान्तं द्विषां ध्यात्वैवं समराङ्गणस्थितमथा नेयस्वहृतपङ्कजे सम्पूज्याखिलपूजनोक्तविधिना सम्प्रार्थयेदर्चितम् हनुमन्नञ्जनासूनो महाबलपराक्रमा लोलल्लाङ्गूलपातेन ममारातिन्निपातय मर्कटाधिपमार्तण्डं मण्डलग्रासकारकं लोलल्लाङ्गूलपातेन ममारातिन्निपातय अक्षक्षपणपिङ्गाक्ष क्षितिजासुक्षयङ्कर लोलल्लाङ्गूलपातेन ममारातिन्निपातय रुद्रावतार संसार दुःखभारापहारकं लोलल्लाङ्गूलपातेन ममारातिन्निपातय श्रीरामचरणाम्भोज मधुपायितमानस लोलल्लाङ्गूलपातेन ममारातिन्निपातय वालिकालरदक्लान्तं सुग्रीवोन्मोचनप्रभो लोलल्लाङ्गूलपातेन ममारातिन्निपातय सीताविरहवारेश भग्नसीतेशतारकं लोलल्लाङ्गूलपातेन ममारातिन्निपातय रक्षो राजप्रतापाग्नि दह्यमान जगद्वन लोलल्लाङ्गूलपातेन ममारातिन्निपातय ग्रस्ताशेष जगत्स्वास्थ्यं राक्षसाम्भोधिमन्दरं लोलल्लाङ्गूलपातेन ममारातिन्निपातय पुच्छगुच्छस्फुरद्वीरं जगद्जग्दारिपत्तनं लोलल्लाङ्गूलपातेन ममारातिन्निपातय जगन्मनोदुर्लङ्घ्यं पारावारविलङ्घनं लोलल्लाङ्गूलपातेन ममारातिन्निपातय स्मृतमात्रसमस्तस्तेष्टपूरकप्रणतप्रियं लोलल्लाङ्गूलपातेन ममारातिन्निपातय रात्रिञ्चरचमोराशिं कर्तनैकविकर्तनं लोलल्लाङ्गूलपातेन ममारातिन्निपातय जानकी जानकी जानी प्रेमपात्र परन्तप लोलल्लाङ्गूलपातेन ममारातिन्निपातय भीमादिकमहावीरं वीरावेशावतारकं लोलल्लाङ्गूलपातेन ममारातिन्निपातय वैदेही विरहाक्रान्तं रामरोषैकविग्रहं लोलल्लाङ्गूलपातेन ममारातिन्निपातय वज्राङ्गनखदष्ट्रेष वज्रिवज्रावगुण्ठनं
लोलल्लाङ्गुलपातेन ममारातिन्निपातय अखर्व गर्व गन्धर्व पर्वतोद्भेदनस्वर लोलल्लाङ्गुलपातेन ममारातिन्निपातय लक्ष्मणप्राणसन्त्राण त्राततीक्ष्णकरान्वय लोलल्लाङ्गुलपातेन ममारातिन्निपातय रामादिविप्रयोगार्थं भरताद्यार्तिनाशनं लोलल्लाङ्गुलपातेन ममारातिन्निपातय द्रोणाचलसमुत्क्षेपं समुत्क्षिप्तारिवैभवं लोलल्लाङ्गुलपातेन ममारातिन्निपातय सीताशीर्वादसम्पन्ना समस्तावयवाक्षता लोललाङ्गुलपातेन ममारातिन्निपातय इत्येवमश्वत्थतलोपविष्टः शत्रुञ्जयं नाम पठेस्त्वयं यः स शीघ्रमेवास्तसमस्तशत्रुः प्रमोदते मारुतजप्रसादात्। अथ श्री घटिकाचल हनुमतस्तोत्रम्। शङ्खचक्रधरं देवं घटिकाचलवासिनं योगारूढं याञ्जनेयं वायुपुत्रं नमाम्यहं भक्ताभीष्टप्रदातारं चतुर्बाहुविराजितं दिवाकरद्युतिनिभं वन्देऽहं पवनात्मजं कौपीनमेखलासूत्रं स्वर्णकुण्डलमण्डितं लङ्घिताब्धिं रामदूतं नमामि सततं हरिं दैत्यानां नाशनार्थाय महाकायधरं विभुं गदाधरकरो यस्तं वन्देऽहं मारुतात्मजं नृसिंहाभिमुखो भूत्वा पर्वताग्रे च संस्थितं वाञ्छन्तं ब्रह्मपदवीं नमामि कपिनायकं बालादित्यवपुष्कं च सागरोत्तारकारकं समीरवेगं देवेशं वन्देह्यमितविक्रमं पदमरागारुणमणि शोभितं कामरूपिणं पारिजाततरुस्थं च वन्देऽहं वनचारिणं रामदूत नमस्तुभ्यं पादपदमार्चनं सदा देहि मे वाञ्छितफलं पुत्रपौत्रप्रवर्धनम् इदं स्तोत्रं पठेन्नित्यं प्रातः काले द्विजोत्तमः तस्याभीष्टं ददात्याशु रामभक्तो महाबलः। वन्दे वानरनारसिंह खगराट् क्रोडाश्ववक्त्रान्वितं दिव्यालङ्करणं त्रिपञ्चनयनं देदीप्यमानं रुचां हस्ताब्जैरसिखेटपुस्तकसुधा कुम्भाङ्कुशाद्रिमहलं खट्वाङ्गं फणिभूरुहं दशभुजं सर्वारिवीरापहं। श्रीरामदूताय आञ्जनेयाय वायुपुत्राय महाबलाय सीताशोकनिवारणाय महाबलप्रचण्डाय लङ्कापुरीदहनाय फाल्गुनसखाय कोलाहलसकलब्रह्माण्डविश्वरूपाय सप्तसमुद्रान्तराललङ्घिताय पिङ्गलनयनायामितविक्रमाय सूर्यबिम्बफलसेवाधिष्ठितपराक्रमाय सञ्जीवन्या अङ्गदलक्ष्मणमहाकपिसैन्यप्राणदात्रे दशग्रीवविध्वंसनाय रामेष्टाय सीतासहितरामचन्द्रवरप्रसादाय षट्प्रयोगागमपञ्चमुखी हनुमन्मन्त्रजपे विनियोगः। ॐ हरिमर्कटमर्कटाय स्वाहा
ॐ हरिमर्कटमर्कटाय वं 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 वषट् स्वाहा। ॐ हरिमर्कटमर्कटाय फं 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 फट् स्वाहा। ॐ हरिमर्कटमर्कटाय खं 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 मारणाय स्वाहा। ॐ हरिमर्कटमर्कटाय ठं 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 स्तम्भराय स्वाहा। ॐ हरिमर्कटमर्कटाय डं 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 आकर्षणाय सकलसम्पत्कराय पंचमुखी वीर हनुमते स्वाहा। ॐ ढं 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 कूर्ममूर्तये पंचमुखी हनुमते पारयन्त्रतन्त्रोच्चाटनाय स्वाहा। कं खं गं घं ङं चं छं जं झं यं टं ठं डं ढं णं तं थं दं धं नं पं फं बं भं मं यं रं लं वं शं सं शं हं शं स्वाहा इति दिग्बन्धः। ॐ पूर्वकपिमुखाय पंचमुखी हनुमते ठं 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 सकलशत्रुसंहरणाय स्वाहा। ॐ दक्षिणमुखाय पंचमुखी हनुमते करालवदनाय नरसिंहाय ह्रां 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 सकलभूतप्रेतदमनाय स्वाहा। ॐ पश्चिममुखाय गरुडासनाय पंचमुखी वीर हनुमते मं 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 सकलविषहराय स्वाहा। ॐ उत्तरमुखे आदिवराहाय लं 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 नरसिंहाय नीलकण्ठाय पंचमुखी हनुमते स्वाहा। ॐ अंजनासुताय वायुपुत्राय महाबलाय रामेष्टफाल्गुनसखाय सीताशोकनिवारणाय लक्ष्मणप्राणरक्षकाय कपिसैन्यप्रकाशाय दशग्रीवाभिमानदहनाय श्रीरामचन्द्रवरप्रसादकाय महावीर्याय प्रथमब्रह्माण्डनायकाय पंचमुखी हनुमते भूतप्रेतपिशाच ब्रह्मराक्षस शाकिनी डाकिनी अंतरिक्षगृह परयंत्र परतंत्र सर्वग्रहोच्चाटनाय सकलशत्रुसंहरणाय पंचमुखी हनुमद्वरप्रसादाय सर्वरक्षकाय जं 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 स्वाहा। पठित्वेदं तु कवचं महान्तं कवचं पठेत् एकवारं पठे नित्यं सर्वशत्रुनिवारणं द्विवारं तो पठे नित्यं पुत्रपौत्रप्रवर्धनं त्रिवारं पठते नित्यं सर्वसम्पत्करं परं चतुर्वारं पठे नित्यं सर्वमर्त्यवशङ्करं पंचवारं पठे नित्यं सर्वरोगनिवारणं षड्वारं तो पठे नित्यं सर्वदेववशीकरं सप्तवारं पठे नित्यं सर्वकामार्थसिद्धिदम् अष्टवारं पठे नित्यं सर्वसौभाग्यदायकं नववारं पठे नित्यं सर्वैश्वर्यप्रदायकं दशवारं पठे नित्यं त्रैलोक्यज्ञानदर्शनम् एकादशं पठे नित्यं सर्वसिद्धिं लभेन्नरः कवचं स्मृतिमात्रेण महालक्ष्मीफलप्रदं तस्माच्च प्रयता भाव्यं कार्यं हनुमतः प्रियं। श्रीलाङ्गूलास्त्रशत्रुञ्जय हनुमतस्तोत्रम् अथ ध्यानम्। श्रीमन्तं हनुमन्तमातररिपो भेदभोभृत्तटभ्राजितं चाल्पद्वालधिबन्धवैर्निचयं चामीकराद्रिप्रभम् अष्टौ रक्तपिशङ्गनेत्रनलिनं भ्रूभङ्गभङ्गस्फुरत् प्रोद्यच्चण्डमयोखमण्डलमुखं दुःखापहं दुःखिनां कौपीनं कटिसूत्रमोञ्जजिनयुग देहं विदेहात्मजा प्राणाधीशपदारविन्दनिरतं स्वान्तः कृतान्तं द्विषां ध्यात्वैवं समराङ्गणस्थितमथा नेयस्वहृतपङ्कजे सम्पूज्याखिलपूजनोक्तविधिना सम्प्रार्थयेदर्चितम् हनुमन्नञ्जनासूनो महाबलपराक्रमा लोलल्लाङ्गूलपातेन ममारातिन्निपातय मर्कटाधिपमार्तण्डं मण्डलग्रासकारकं लोलल्लाङ्गूलपातेन ममारातिन्निपातय अक्षक्षपणपिङ्गाक्ष
क्षितिजासुक्षयङ्कर लोलल्लाङ्गूलपातेन ममारातिन्निपातय रुद्रावतार संसार दुःखभारापहारक लोलल्लाङ्गूलपातेन ममारातिन्निपातय श्रीरामचरणाम्भोज मधुपायित मानस लोलल्लाङ्गूलपातेन ममारातिन्निपातय वालिकालरदक्लान्त सुग्रीवोन्मोचन प्रभो लोलल्लाङ्गूलपातेन ममारातिन्निपातय सीताविरहवारेश भग्नसीतेश तारक लोलल्लाङ्गूलपातेन ममारातिन्निपातय रक्षो राजप्रतापाग्नि दह्यमान जगद्वन लोलल्लाङ्गूलपातेन ममारातिन्निपातय ग्रस्ताशेष जगत्स्वास्थ्य राक्षसाम्भोधिमन्दर लोलल्लाङ्गूलपातेन ममारातिन्निपातय पुच्छगुच्छस्फुरद्वीर जगद्जग्दारिपत्तन लोलल्लाङ्गूलपातेन ममारातिन्निपातय जगन्मनो दुर्लङ्घ्य पारावारविलङ्घन लोलल्लाङ्गूलपातेन ममारातिन्निपातय स्मृतमात्र समस्तस्तेष्टपूरक प्रणतप्रिय लोलल्लाङ्गूलपातेन ममारातिन्निपातय रात्रिञ्चरचमोराशीं कर्तनैकविकर्तन लोलल्लाङ्गूलपातेन ममारातिन्निपातय जानकी जानकी जानी प्रेमपात्र परन्तप लोलल्लाङ्गूलपातेन ममारातिन्निपातय भीमादिकमहावीर वीरावेशावतारक लोलल्लाङ्गूलपातेन ममारातिन्निपातय वैदेही विरहाक्रान्त रामरोषैकविग्रह लोलल्लाङ्गूलपातेन ममारातिन्निपातय वज्राङ्गनखदष्ट्रेष वज्रिवज्रावगुण्ठन लोलल्लाङ्गूलपातेन ममारातिन्निपातय अखर्वगर्वगन्धर्व पर्वतोद्भेदनस्वर लोलल्लाङ्गूलपातेन ममारातिन्निपातय लक्ष्मणप्राणसन्त्राण त्राततीक्ष्णकरान्वय लोलल्लाङ्गूलपातेन ममारातिन्निपातय रामादिविप्रयोगार्थ भरताद्यार्तिनाशन लोलल्लाङ्गूलपातेन ममारातिन्निपातय द्रोणाचलसमुत्क्षेप समुत्क्षिप्तारिवैभव लोलल्लाङ्गूलपातेन ममारातिन्निपातय सीताशीर्वादसम्पन्न समस्तावयवाक्षत लोलल्लाङ्गूलपातेन ममारातिन्निपातय इत्येवमश्वत्थतलोपविष्टः शत्रुञ्जयं नाम पठेस्त्वयं यः स शीघ्रमेवास्तसमस्तशत्रुः प्रमोदते मारुतजप्रसादात्। अथ श्री घटिकाचल हनुमतस्तोत्रम्। शङ्खचक्रधरं देवं घटिकाचलवासिनं योगारूढं याञ्जनेयं वायुपुत्रं नमाम्यहं भक्ताभीष्टप्रदातारं चतुर्बाहुविराजितं दिवाकरद्युतिनिभं वन्देऽहं पवनात्मजं
कौपीनमेखलासूत्रं स्वर्णकुण्डलमण्डितं लङ्घिताब्धिं रामदूतं नमामि सततं हरिं। दैत्यानां नाशनार्थाय महाकायधरं विभो गदाधरकरो यस्तं वन्देऽहं मारुतात्मजं। नृसिंहाभिमुखो भूत्वा पर्वताग्रे च संस्थितं वाञ्छन्तं ब्रह्मपदवीं नमामि कपिनायकं। बालादित्यवपुष्कं च सागरोत्तारकारकं समीरवेगं देवेशं वन्देह्यमितविक्रमं। पदमरागारुणमणि शोभितं कामरूपिणं पारिजाततरुस्थं च वन्देऽहं वनचारिणं। रामदूत नमस्तुभ्यं पादपदमार्चनं सदा देहि मे वाञ्छितफलं पुत्रपौत्रप्रवर्धनम्। इदं स्तोत्रं पठेन्नित्यं प्रातः काले द्विजोत्तमः तस्याभीष्टं ददात्याशु रामभक्तो महाबलः। वन्दे वानरनारसिंह खगराट् क्रोडाश्ववक्त्रान्वितं दिव्यालङ्करणं त्रिपञ्चनयनं देदीप्यमानं रुचाम्। हस्ताब्जैरसिखेटपुस्तकसुधा कुम्भाङ्कुशाद्रिमहलं खट्वाङ्गं फणिभूरुहं दशभुजं सर्वारिवीरापहं। श्रीरामदूताय आञ्जनेयाय वायुपुत्राय महाबलाय सीताशोकनिवारणाय महाबलप्रचण्डाय लङ्कापुरीदहनाय फाल्गुनसखाय कोलाहल सकल ब्रह्मांड विश्वरूपाय सप्तसमुद्रान्तराललङ्घिताय पिङ्गलनयनायामित विक्रमाय सूर्यबिम्बफल सेवाधिष्ठित पराक्रमाय संजीवन्या अंगदलक्ष्मण महाकपिसैन्य प्राणदात्रे दशग्रीव विद्वंसनाय रामेष्टाय सीतासहित रामचंद्रवर प्रसादाय षट्प्रयोगागम पंचमुखी हनुमन मंत्र जपे विनियोगः। ओम हरिमर्कटमर्कटाय स्वाहा। ओम हरिमर्कटमर्कटाय वं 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 वषट् स्वाहा। ओम हरिमर्कटमर्कटाय फं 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 फट् स्वाहा। ओम हरिमर्कटमर्कटाय खं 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 मारणाय स्वाहा। ओम हरिमर्कटमर्कटाय ठं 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 स्तम्भराय स्वाहा। ओम हरिमर्कटमर्कटाय डं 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 आकर्षणाय सकल संपत्कराय पंचमुखी वीर हनुमते स्वाहा। ओम ढं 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 कूर्ममूर्तये पंचमुखी हनुमते पारयंत्र तंत्रोच्चाटनाय स्वाहा। कं खं गं घं ङं चं छं जं झं यं टं ठं डं ढं णं तं थं दं धं नं पं फं बं भं मं यं रं लं वं शं सं शं हं शं स्वाहा इति दिग्बन्धः। ओम पूर्वकपिमुखाय पंचमुखी हनुमते ठं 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 सकल शत्रु संहरणाय स्वाहा। ओम दक्षिणमुखाय पंचमुखी हनुमते करालवदनाय नरसिंहाय ह्रां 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 सकल भूत प्रेत दमनाय स्वाहा। ओम पश्चिम मुखाय गरुडासनाय पंचमुखी वीर हनुमते मम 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 सकल विषहराय स्वाहा। ओम उत्तर मुखे आदिवराहाय लं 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 नृसिंहाय नीलकंठाय पंचमुखी हनुमते स्वाहा। ओम अंजनासुताय वायुपुत्राय महाबलाय रामेष्टफाल्गुनसखाय सीताशोकनिवारणाय लक्ष्मणप्राणरक्षकाय कपिसैन्यप्रकाशाय दशग्रीवाभिमानदहनाय श्रीरामचन्द्रवरप्रसादकाय महावीर्याय प्रथम ब्रह्माण्डनायकाय
पंचमुखी हनुमते भूत प्रेत पिशाच ब्रह्म राक्षस शाकिनी डाकिनी अंतरिक्ष गृह परयंत्र परतंत्र सर्वग्रहोच्चाटनाय सकल शत्रु संहरणाय पंचमुखी हनुमद्वर प्रसादाय सर्वरक्षकाय जम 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 स्वाहा। पठित्वेदं तु कवचं महान्तं कवचं पठेत् एकवारं पठे नित्यं सर्वशत्रुनिवारणं द्विवारं तो पठे नित्यं पुत्रपौत्र प्रवर्धनं त्रिवारं पठते नित्यं सर्वसम्पत्करं परं चतुर्वारं पठे नित्यं सर्वमर्त्यवशङ्करं पंचवारं पठे नित्यं सर्वरोगनिवारणं षड्वारं तो पठे नित्यं सर्वदेववशीकरं सप्तवारं पठे नित्यं सर्वकामार्थसिद्धिदम् अष्टवारं पठे नित्यं सर्वसौभाग्यदायकं नववारं पठे नित्यं सर्वैश्वर्यप्रदायकं दशवारं पठे नित्यं त्रैलोक्यज्ञानदर्शनम् एकादशं पठे नित्यं सर्वसिद्धिं लभेन्नरः कवचं स्मृतिमात्रेण महालक्ष्मी फलप्रदम् तस्माच्च प्रयता भाव्यं कार्यं हनुमतः प्रियं। श्रीलाङ्गूलास्त्रशत्रुञ्जय हनुमतस्तोत्रम् अथ ध्यानम्। श्रीमन्तं हनुमन्तमातररिपो भेदभोभृत्तटभ्राजितं चाल्पद्वालधिबन्धवैर्निचयं चामीकराद्रिप्रभम् अष्टौ रक्तपिशङ्गनेत्रनलिनं भ्रूभङ्गभङ्गस्फुरत् प्रोद्यच्चण्डमयूखमण्डलमुखं दुःखापहं दुःखिनां कौपीनं कटिसूत्रमोञ्जजिनयुग देहं विदेहात्मजा प्राणाधीशपदारविन्दनिरतं स्वान्तः कृतान्तं द्विषां ध्यात्वैवं समराङ्गणस्थितमथा नेयस्वहृतपङ्कजे सम्पूज्याखिलपूजनोक्तविधिना सम्प्रार्थयेदर्चितम् हनुमन्नञ्जनासूनो महाबलपराक्रमा लोलल्लाङ्गूलपातेन ममारातिन्निपातय मर्कटाधिपमार्तण्डं मण्डलग्रासकारकं लोलल्लाङ्गूलपातेन ममारातिन्निपातय अक्षक्षपणपिङ्गाक्ष क्षितिजासुक्षयङ्कर लोलल्लाङ्गूलपातेन ममारातिन्निपातय रुद्रावतार संसार दुःखभारापहारकं लोलल्लाङ्गूलपातेन ममारातिन्निपातय श्रीरामचरणाम्भोज मधुपायितमानस लोलल्लाङ्गूलपातेन ममारातिन्निपातय वालिकालरदक्लान्तं सुग्रीवोन्मोचनप्रभो लोलल्लाङ्गूलपातेन ममारातिन्निपातय सीताविरहवारीश भग्नसीतेशतारकं लोलल्लाङ्गूलपातेन ममारातिन्निपातय रक्षो राजप्रतापाग्नि दह्यमान जगद्वन लोलल्लाङ्गूलपातेन ममारातिन्निपातय ग्रस्ताशेष जगत्स्वास्थ्यं राक्षसाम्भोधिमन्दरं लोलल्लाङ्गूलपातेन ममारातिन्निपातय पुच्छगुच्छस्फुरद्वीरं जगद्जग्दारिपत्तनं लोलल्लाङ्गूलपातेन ममारातिन्निपातय जगन्मनोदुर्लङ्घ्य पारावारविलङ्घनं लोलल्लाङ्गूलपातेन ममारातिन्निपातय स्मृतमात्रसमस्तस्तेष्टपूरकप्रणतप्रियं लोलल्लाङ्गूलपातेन
ममाराति निपातय रात्रिञ्चरचमोराशीं करतनैकविकर्तनं लोलल्लाङ्गोलपातेन ममाराति निपातय जानकी जानकी जानी प्रेम पात्र परन्तप लोलल्लाङ्गोलपातेन ममाराति निपातय भीमादिकमहावीर वीरावेशावतारकं लोलल्लाङ्गोलपातेन ममाराति निपातय वैदेही विरहाक्रान्तं रामरोषैकविग्रहं लोलल्लाङ्गोलपातेन ममाराति निपातय वज्राङ्गनखदष्ट्रेश वज्रिवज्रावगुण्ठनं लोलल्लाङ्गोलपातेन ममाराति निपातय अखर्वगर्वगन्धर्व पर्वतोद्भेदनस्वर लोलल्लाङ्गोलपातेन ममाराति निपातय लक्ष्मणप्राणसन्त्राण त्राततीक्ष्णकरान्वयं लोलल्लाङ्गोलपातेन ममाराति निपातय रामादिविप्रयोगार्थं भरताद्यार्तिनाशनं लोलल्लाङ्गोलपातेन ममाराति निपातय द्रोणाचलसमुत्क्षेपं समुत्क्षिप्तारिवैभवं लोलल्लाङ्गोलपातेन ममाराति निपातय सीताशीर्वादसम्पन्न समस्तावयवाक्षत लोललाङ्गोलपातेन ममाराति निपातय इत्येवमश्वत्थतलोपविष्टः शत्रुञ्जयं नाम पठेस्त्वयं यः स शीघ्रमेवास्तसमस्तशत्रुः प्रमोदते मारुतजप्रसादात्। अथ श्री घटिकाचल हनुमतस्तोत्रम् शङ्खचक्रधरं देवं घटिकाचलवासिनं योगारूढं याञ्जनेयं वायुपुत्रं नमाम्यहं भक्ताभीष्टप्रदातारं चतुर्बाहुविराजितं दिवाकरद्युतिनिभं वन्देऽहं पवनात्मजं कौपीनमेखलासूत्रं स्वर्णकुण्डलमण्डितं लङ्घिताब्धिं रामदूतं नमामि सततं हरिं दैत्यानां नाशनार्थाय महाकायधरं विभुं गदाधरकरो यस्तं वन्देऽहं मारुतात्मजं नृसिंहाभिमुखो भूत्वा पर्वताग्रे च संस्थितं वाञ्छन्तं ब्रह्मपदवीं नमामि कपिनायकं बालादित्यवपुष्कं च सागरोत्तारकारकं समीरवेगं देवेशं वन्देह्यमितविक्रमं पदमरागारुणमणि शोभितं कामरूपिणं पारिजाततरुस्थं च वन्देऽहं वनचारिणं रामदूत नमस्तुभ्यं पादपदमार्चनं सदा देहि मे वाञ्छितफलं पुत्रपौत्रप्रवर्धनम् इदं स्तोत्रं पठेन्नित्यं प्रातः काले द्विजोत्तमः तस्याभीष्टं ददात्याशु रामभक्तो महाबलः। वन्दे वानरनारसिंह खगराट् क्रोडाश्ववक्त्रान्वितं दिव्यालङ्करणं त्रिपञ्चनयनं देदीप्यमानं रुचां हस्ताब्जैरसिखेटपुस्तकसुधा कुम्भाङ्कुशाद्रिमहलं
खट्वांगं फणिभूरुहं दशभुजं सर्वारिवीरापहं श्रीरामदूताय आञ्जनेयाय वायुपुत्राय महाबलाय सीताशोकनिवारणाय महाबलप्रचण्डाय लङ्कापुरी दहनाय फाल्गुनसखाय कोलाहलसकलब्रह्माण्डविश्वरूपाय सप्तसमुद्रान्तराललङ्घिताय पिङ्गलनयनायामितविक्रमाय सूर्यबिम्बफलसेवाधिष्ठितपराक्रमाय सञ्जीवन्या अङ्गदलक्ष्मणमहाकपिसैन्यप्राणदात्रे दशग्रीवविध्वंसनाय रामेष्टाय सीतासहितरामचन्द्रवरप्रसादाय षट्प्रयोगागमपञ्चमुखी हनुमन्मन्त्रजपे विनियोगः। ॐ हरिमर्कटमर्कटाय स्वाहा। ॐ हरिमर्कटमर्कटाय वं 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 वषट् स्वाहा। ॐ हरिमर्कटमर्कटाय फं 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 फट् स्वाहा। ॐ हरिमर्कटमर्कटाय खं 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 मारणाय स्वाहा। ॐ हरिमर्कटमर्कटाय ठं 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 स्तम्भराय स्वाहा। ॐ हरिमर्कटमर्कटाय डं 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 आकर्षणाय सकलसम्पत्कराय पंचमुखी वीर हनुमते स्वाहा। ॐ ढं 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 कूर्ममूर्तये पंचमुखी हनुमते पारयन्त्रतन्त्रोच्चाटनाय स्वाहा। कं खं गं घं ङं चं छं जं झं यं टं ठं डं ढं णं तं थं दं धं नं पं फं बं भं मं यं रं लं वं शं सं शं हं शं स्वाहा इति दिग्बन्धः। ॐ पूर्वकपिमुखाय पंचमुखी हनुमते ठं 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 सकलशत्रुसंहरणाय स्वाहा। ॐ दक्षिणमुखाय पंचमुखी हनुमते करालवदनाय नरसिंहाय ह्रां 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 सकलभूतप्रेतदमनाय स्वाहा। ॐ पश्चिममुखाय गरुडासनाय पंचमुखी वीर हनुमते मं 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 सकलविषहराय स्वाहा। ॐ उत्तरमुखे आदिवराहाय लं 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 नरसिंहाय नीलकण्ठाय पंचमुखी हनुमते स्वाहा। ॐ अंजनासुताय वायुपुत्राय महाबलाय रामेष्टफाल्गुनसखाय सीताशोकनिवारणाय लक्ष्मणप्राणरक्षकाय कपिसैन्यप्रकाशाय दशग्रीवाभिमानदहनाय श्रीरामचन्द्रवरप्रसादकाय महावीर्याय प्रथमब्रह्माण्डनायकाय पंचमुखी हनुमते भूतप्रेतपिशाच ब्रह्मराक्षस शाकिनी डाकिनी अंतरिक्षगृह परयंत्र परतंत्र सर्वग्रहोच्चाटनाय सकलशत्रुसंहरणाय पंचमुखी हनुमद्वरप्रसादाय सर्वरक्षकाय जं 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 स्वाहा। पठित्वेदं तु कवचं महान्तं कवचं पठेत् एकवारं पठे नित्यं सर्वशत्रुनिवारणं द्विवारं तो पठे नित्यं पुत्रपौत्रप्रवर्धनं त्रिवारं पठते नित्यं सर्वसम्पत्करं परं चतुर्वारं पठे नित्यं सर्वमर्त्यवशङ्करं पंचवारं पठे नित्यं सर्वरोगनिवारणं षड्वारं तो पठे नित्यं सर्वदेववशीकरं सप्तवारं पठे नित्यं सर्वकामार्थसिद्धिदम् अष्टवारं पठे नित्यं सर्वसौभाग्यदायकं नववारं पठे नित्यं सर्वैश्वर्यप्रदायकं दशवारं पठे नित्यं त्रैलोक्यज्ञानदर्शनम् एकादशं पठे नित्यं सर्वसिद्धिं लभेन्नरः कवचं स्मृतिमात्रेण महालक्ष्मीफलप्रदम् तस्माच्च प्रयता भाव्यं कार्यं हनुमतः प्रियं। श्रीलाङ्गूलास्त्रशत्रुञ्जय हनुमतस्तोत्रम् अथ ध्यानम्। श्रीमन्तं हनुमन्तमातररिपो भेदभोभृत्तटभ्राजितं चाल्पद्वालधिबन्धवैर्निचयं चामीकराद्रिप्रभम् अष्टौ रक्तपिशङ्गनेत्रनलिनं भ्रूभङ्गभङ्गस्फुरत् प्रोद्यच्चण्डमयोखमण्डलमुखं दुःखापहं दुःखिनां कौपीनं कटिसूत्रमोञ्जजिनयुग
देहं विदेहात्मजा प्राणाधीश पदारविन्दनिरतं स्वान्तः कृतान्तं द्विषां ध्यात्वैवं समराङ्गणस्थितमथा नेयस्वहृतपङ्कजे सम्पूज्याखिलपूजनोक्तविधिना सम्प्रार्थयेदर्चितम् हनुमन्नञ्जनासूनो महाबलपराक्रमा लोलल्लाङ्गूलपातेन ममारातिन्निपातय मर्कटाधिपमार्तण्डं मण्डलग्रासकारकं लोलल्लाङ्गूलपातेन ममारातिन्निपातय अक्षक्षपणपिङ्गाक्ष क्षितिजासुक्षयङ्कर लोलल्लाङ्गूलपातेन ममारातिन्निपातय रुद्रावतार संसार दुःखभारापहारकं लोलल्लाङ्गूलपातेन ममारातिन्निपातय श्रीरामचरणाम्भोज मधुपायितमानस लोलल्लाङ्गूलपातेन ममारातिन्निपातय वालिकालरदक्लान्तं सुग्रीवोन्मोचनप्रभो लोलल्लाङ्गूलपातेन ममारातिन्निपातय सीताविरहवारेश भग्नसीतेशतारकं लोलल्लाङ्गूलपातेन ममारातिन्निपातय रक्षो राजप्रतापाग्नि दह्यमान जगद्वन लोलल्लाङ्गूलपातेन ममारातिन्निपातय ग्रस्ताशेष जगत्स्वास्थ्यं राक्षसाम्भोधिमन्दरं लोलल्लाङ्गूलपातेन ममारातिन्निपातय पुच्छगुच्छस्फुरद्वीरं जगद्जग्दारिपत्तनं लोलल्लाङ्गूलपातेन ममारातिन्निपातय जगन्मनोदुर्लङ्घ्य पारावारविलङ्घनं लोलल्लाङ्गूलपातेन ममारातिन्निपातय स्मृतमात्रसमस्तस्तेष्टपूरकप्रणतप्रियं लोलल्लाङ्गूलपातेन ममारातिन्निपातय रात्रिञ्चरचमोराशिं कर्तनैकविकर्तनं लोलल्लाङ्गूलपातेन ममारातिन्निपातय जानकी जानकी जानी प्रेमपात्र परन्तप लोलल्लाङ्गूलपातेन ममारातिन्निपातय भीमादिकमहावीरं वीरावेशावतारकं लोलल्लाङ्गूलपातेन ममारातिन्निपातय वैदेही विरहाक्रान्तं रामरोषैकविग्रहं लोलल्लाङ्गूलपातेन ममारातिन्निपातय वज्राङ्गनखदष्ट्रेश वज्रिवज्रावगुण्ठनं लोलल्लाङ्गूलपातेन ममारातिन्निपातय अखर्वगर्वगन्धर्व पर्वतोद्भेदनस्वर लोलल्लाङ्गूलपातेन ममारातिन्निपातय लक्ष्मणप्राणसन्त्राण त्राततीक्ष्णकरान्वयं लोलल्लाङ्गूलपातेन ममारातिन्निपातय रामादिविप्रयोगार्थं भरताद्यार्तिनाशनं लोलल्लाङ्गूलपातेन ममारातिन्निपातय द्रोणाचलसमुत्क्षेपं समुत्क्षिप्तारिवैभवं लोलल्लाङ्गूलपातेन ममारातिन्निपातय सीताशीर्वादसम्पन्न समस्तावयवाक्षत
लोललाङ्गोलपातेन ममारातिन्निपातय इत्येवमश्वत्थतलोपविष्टः शत्रुञ्जयं नाम पठेस्त्वयं यः स शीघ्रमेवास्तसमस्तशत्रुः प्रमोदते मारुतजप्रसादात्। अथ श्री घटिकाचल हनुमतस्तोत्रम्। शङ्खचक्रधरं देवं घटिकाचलवासिनं योगारूढं ह्याञ्जनेयं वायुपुत्रं नमाम्यहं भक्ताभीष्टप्रदातारं चतुर्बाहुविराजितं दिवाकरद्युतिनिभं वन्देऽहं पवनात्मजम्। कौपीनमेखलासूत्रं स्वर्णकुण्डलमण्डितं लङ्घिताब्धिं रामदूतं नमामि सततं हरिं। दैत्यानां नाशनार्थाय महाकायधरं विभुं गदाधरकरो यस्तं वन्देऽहं मारुतात्मजम्। नृसिंहाभिमुखो भूत्वा पर्वताग्रे च संस्थितं वाञ्छन्तं ब्रह्मपदवीं नमामि कपिनायकं। बालादित्यवपुष्कं च सागरोत्तारकारकं समीरवेगं देवेशं वन्दे ह्यमितविक्रमम्। पदमरागारुणमणि शोभितं कामरूपिणं पारिजाततरुस्थं च वन्देऽहं वनचारिणं। रामदूत नमस्तुभ्यं पादपदमार्चनं सदा देहि मे वाञ्छितफलं पुत्रपौत्रप्रवर्धनम्। इदं स्तोत्रं पठेन्नित्यं प्रातः काले द्विजोत्तमः तस्याभीष्टं ददात्याशु रामभक्तो महाबलः।